सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहैं तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति ॐ प्रणो देवी धीनामवित्र्यवतु ॐ संसरस्वत्यै नमः ॐ घणानां त्वा गणपतिगुं हवामहे कभिं कभीनामुपमश्रवस्तमम् ज्येष्ठराज्यं ब्रह्मणां ब्रह्मणस्पद आनशृण्वनोतिपे सीतसाधनम् ॐ श्रीमहागणपतये नमः ॐ गौरीमी मायसलिलानि तक्षत्येकपति द्युपदे सा अष्टापदी नवपदे बभुभुषे सहस्राक्षरपरमेव्यो मन् ॐ श्री गौर्ये नमः ॐ ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आदारं सर्वविद्यानां हयग्रीवमुपास्महे ॐ गुरुर्ब्रह्म गुरुर्विष्णुः गुरुर्देवो गुरुर महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरभे नमः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीगुरुभ्यो नमः सौन्दर्यलहरी कर्त्रे सर्वमङ्कळदायिने शङ्कराचार्यवर्याय यतिराचायते नमः शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्तितुमपि अदस्त्वामाराद्यां हरिहरविरिञ्झादिभिरपि प्रणन्तुं स्तोदुं वा कदमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्खेरुहभवम् विरिञ्जिस्सञ्जिन्वन् विरचयदि लोकानविकलं वहत्वेन शौरिः कदमपि सहस्रेण शिरसां हरः संक्षुभ्रीनं भजति बसिदोद्धूलनविधिम् दो अविद्यानामन्दस्तिमिरमिहिरद्वीपनकरी जटानां चैधन्यस्तबकमकरन्दसुति छरी दरिद्राणां चिन्ता मणिगुणनिका जन्मजलदो निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वधन्यः पाणिभ्याम् अभयवरदो दैव दगणः त्वमेका नैवासि प्रकटितवरा भीत्यभिनया भयात्रादुं दादुं स्फलमभिजवाञ्जासमधिगं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणदजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि पुररिपुमपिक्षोभमनयद् स्मरोतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता धनुःपौष्पं मौर्वी मधुकरमयी पञ्चविशिकाः वसन्दस्सामन्तो मलयमरुदायो दनरतः तदाप्येगः सर्वं हिमगिरिसुते कामपि कृपाम् अभांग ते लब्ध्वा जगति को विजयते कोणत कांजी दामा खरी खलब कुंभस्तननता परीक्षीणा मध्ये परिणद शरच्चंद्रवदना धनुर्भाणान पाशं शृणिमभि ददाना करतलैः पुरस्तादास्तां नः पुरुषिका। सुदासिन्दोर्मध्ये सुरविडपि वाडी परिवृते मणिद्वीपे दीपो पवनवदि चिन्ता मणिगृहे शिवाकारे मञ्जे परमशिवपर्यङ्कनिलयां भजन्दित्वा धन्याः कतिचनचिदानन्तलहरीं महीं मूलाधारे कमपि मणिपूरे हुदवहं स्थितं स्वादिष्ठाने कृतिमरुतमाकाशमुपरि मनो बिभ्रो मध्ये सकलमपि बित्त्वा कुलपदं सहस्रारे पत्मे सह रहसि पत्या विहरसे सुधा चरणयुगलान्तर्विकलितैः प्रपञ्चं सिञ्चन्ति पुनरभिरसाम् महसः सः अवाप्य स्वां भूमिं भुजगनिबमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपि शिकुलकुण्टे कुहरिणी चतुर्भिः श्रीकण्डैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरभिमूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रुवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्जिप्रभृदयः यता लोकौ सुख्यात् अमरलना यान्ति मनसा तपोभिर्दुष्प्रापा अभिगिरिशसायुज्यपदवी नरं वर्षीयां सं नयनविरसं नर्मसु जडं तवापाङ्गालोके पतितमनुदावन्दिशदशः गलद्वेणीभन्दाः कुजकलशविस्रस्तसिचयाः हठात्रुट्यत्काञ्जो विकलिददुकूलायुवदयः क्षिदोषड् द्विषमधिकपञ्चाशदुतके हुदाशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले द्विवि द्विषट्त्रिंशद् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युबरि तव पादाम्बुजयुगम् शरजोत्स्नाशुद्धा शशियुधजटाजूटमकुटा भरत्रा सत्राणस्फटिकघटिका पुस्तककरा सकृत्वा नत्वा कथमिव सदां सन्निदते मधुक्षीरद्राक्षा मधुरिमधुरीडाफणितयः कवेन्द्राणां छेदः कमलवनबालादपरुचिं भचन्दे ये सन्तः कतिचिदरुणामेव भवती विरिञ्जिप्रेयस्याः तरुणतरशृङ्कारलहरी गभीराभिर्वाग्भिः विधदति सतां व्रञ्चनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्करुजिभिः वशिन्याद्या बिस्त्वा जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महदा भङ्किरुजिभिः वजोपिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणश्रियेसरणिभिः दिवं सर्वामुर्वीं अरुणि मणिमग्ना स्मरति यः भवन्दस्यत्रस्य ध्वनहरिणशालीनयनाः सहोर्वश्या वश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुजयुगमदस्तस्य तददो हरार्दं ध्यायेद्यो हरमहिषिते मन्मतकलां स सद्यः संक्षोभं न वनिदा इति त्यधिलगो त्रिलोकीमप्याशु भ्रमयति किरन्ति मङ्केभ्यः किरण निकुरुम्बा मृदरसं हृदि त्वा मा दत्ते हिमकरशिलामूर्तिमिवयः ससर्पाणां दर्पं शमयदि शगुन्धादिप इव ज्वरप्लुष्टान् दृष्ट्या सुगयति सुधादारशिरया तढिल्लेखा तन्वीं तवनशशिवैश्वानरमयीं निषण्णां षण्णामप् कमलानां तव कलां महापद्माडव्यां मृदिदमलमायेन मनसा महान्द पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि विदरदृष्ट तिं करुणा इति स्तोदुं वाञ्छन् कदा यदि भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निचसायुज्यपदवीं मुगुन्द ब्रह्मेन्द्रस्फुटमगुडनीराचितपदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्दं शम्पोः अपरमभिशङ्के हृदमभूद् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रम् कुटिलशिचूडालमकुटं जगत्सुदे दादा हरिरवदिरुद्रः क्षभयदे तिरस्कुर्वन्नेतत् स्वमपि बभुरीषस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्वादिजशिवः तवाग्न्यामालम्ब्या क्षणाचलिदयोर ब्रूलतिकयो हो त्रयाणां देवानां त्रिगुणजनितानां तवशिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदाहितत्व पादो पादोद्वहनमणिपीडस्य निकटे स्थिता ह्येदे शश्वत मुकुलितकरोत्तं स मकुटाः विरिञ्जि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं केनाशो भजति धनतो याति निधनम् वितन्त्रे माहेन्द्री वितदिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पत्तिरसौ जपो जल्पशिल्पं सकलमपि मुद्राविरचनां गतिः प्रादक्षिण्यक्रमणमशनाद्याहुदिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्ते तव भवतु यन्मे विलसितम् सुदामाप्या स्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमगाद्यादिविशतः कराळं यक्ष्वेलं कबलिदवधक् कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीडं वैरिञ्जं परिहरपुरः कैडबवितः कटोरे कोटीरे स्खलसि जहिजं भारिमकुटम् प्रणम रेश्वेतेषु भवनम् भवस्याभ्युत्थाने भवस्याब्युत्थाने तव परिजनोक्तिर विजयते स्वदेहोद्भूतापि हि गृणि बिरणि माद्य भेरबेतो निशेव्ये नित्येत्वा हमी सता भावयत यहा कि तस् तृनयन सृद्धि तृनयता तो नीरा नीराजन विधि चतुष्ट्यांद्रै सकलमतिसन्धाय भुवनं स्थितस्तत्तः सिद्धिप्रसवपरतन्द्रैः पशुपतिः पुनस्त्वन्निर्बन्धाद् अखिलपुरुषार्थैकघटनास्वधन्त्रं ते तन्त्रं क्षितितलमवातिधरदिदम् शिवशक्तिः शक्तिः कामः स्मरोहं स्मरोहंस तदनुच तदनु च परामारहरयः अमी हृल्लेखाभिः तिसृभिवरवसानेषु घटिताः तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रिदयनमिदमादोत्तवमनोः नितायके नित्ये निरवतिमहाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबध्याक्षवलयाः शिवाग्नो जुह्वन्तः सुरविहृदधाराहुदिशदैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनगम् अदशेष शेषी त्वयमुभयसाधारणतया स्थितः सम्बन्धो समरसपरानन्तपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि मापस्त्वं भूमिः त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववभुषा चितानन्ताकारं शिवयुवतिभावेन विभृशे वाग्ज्ञा चक्रस्तं तव न शशिकोटीद्युदिधरं परम शंभुं वन्ते परिमेलिदा पार्श्वं परचिता यम आराध्यं भक्त्या रवि निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवी अभिशिवसमानव्यवसिताम् कान्द्यायान्द्याः शशिकिरणसारूप्यसरणेः वितोतान्दर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलसंवित्कमलमगरन्दैकरसिकं भजे किमपि महता मानसचरम् यथा लाभादष्टादशगुणितविद्या परिणतिः यथा दत्ते दोषाद् गुणमखिलमद्भ्यः पय इव तव स्वादिष्ठाने हुतमहमदिष्टाय निरतम् तमीडे संवत्त जननी महती सोके लोकान दहदी महति क्रोतकलिते दयाद्रया दृष्टि शिशि मुपचारम रजयती तड़म शक्तिया तिमिरपरिपन्दिस्फुरणया स्फुरन्ना रग्नाभरणपरिणन्द्रेन्द्रधनुषम् तव श्याममेकं कमपि कम मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरितप्तं त्रिभुवनम् तवादारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहात्ताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनगजननी मज्जगदितम् ॐ शान्ति शान्ति शान्तिः